प्रथमस्कन्धः अथैकोनचत्वारिंशोऽध्यायः 39th chapter from sloka 41. निमज्य तस्मिन् सलिले जपन् ब्रह्म सनातनम् तावेव ददृशे क्रूरः रामकृष्णौ समन्वितौ विमज्य तस्मिन् सलिले जपन् ब्रह्म सनातनम् तावेव ददृशे क्रूरः रामकृष्णौ समन्वितौ रथस्थो कथमिह आनकदुन्दुभेः तर्हि स्वित्स्यन्दनेन युन्मज्य व्यचष्टसः रथस्थो कथमिह सुतो आनकदुन्दुभेः तर्हि स्वित्स्यन्दनेन इत्युन्मज्य व्यचष्टसः तत्रापि च यथा पूर्वम् आसीनौ पुनरेव सः यमज्जद्दर्शनं यन्मे उषा किं सलिले तयोः तत्रापि च यथा पूर्वम् आसीनौ पुनरेव सः यमज्जद्दर्शनं यन्मे उषा किं सलिले तयोः यस्तत्रापि सोद्राक्षीत् स्तूयमानमहेश्वरम् सिद्धचारणगन्धर्वैः असुरैर्नतकन्धरैः स्तूयमानमहेश्वरम् सिद्धचारणगन्धर्वैः असुरैर्नतकन्धरैः सहस्रशिरसं देवम् सहस्रफणमौलिनम् नीलाम्बरं विसश्वेतम् शृङ्गैश्वेतमिव स्थितम् सहस्रशिरसं देवम् सहस्रफणमौलिनम् नीलाम्बरं विसश्वेतम् शृङ्गैश्वेतमिव स्थितम् तस्योत्सङ्गे घनश्यामम् पीतकौशेयवाससम् पुरुषं चतुर्भुजं शान्तम् पद्मपद्मपत्रारुणेक्षणम् तस्योत्सङ्गे घनश्यामम् पीतकौशेयवाससम् पुरुषं चतुर्भुजं शान्तम् पद्मपत्रारुणेक्षणम् चारुः प्रसन्नवदनम् चारुप्रसन्नवदनम् चारुहासनिरीक्षणम्
निरीक्षणम् चारुहासनिरीक्षणम् सुभ्रूणसञ्चारुकर्णम् शुभ्रोणसञ्चारुकर्णम् शुभ्रोणसञ्चारुकर्णम् सुकपोलारुणाधरम् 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 चारुप्रसन्नवदनम् चारुहासनिरीक्षणम् शुभ्रोणसञ्चारुकर्णम् सुकपोलारुणाधरम् प्रलम्बपीवरभुजम् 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 तुङ्गां सोरस्फलश्रियम् सोरस्फलश्रियम् स्तुङ्गां सोरस्फलश्रियम् अम्बुकण्ठं निम्ननाभिम् कम्बुकण्ठम् निम्ननाभिम् कम्बुकण्ठम् निम्ननाभिम् वलिमत्पल्लवोदरम् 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 प्रलम्बपीवरभुजम् तुङ्गां सोरस्फलश्रियम् कम्बुकण्ठम् निम्ननाभिम् वलिमत्पल्लवोदरम् बृहत्कटितटश्रोणी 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 करभोरुद्वयान्वितम् भोरुद्वयान्वितम् करभोरुद्वयान्वितम् चारुजानुयुगम् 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 चारुजङ्गायुगलसंयुतम् चारुजङ्घायुगलसंयुतम् चारुजङ्घायुगलसंयुतम् बृहत्कटितटश्रोणी करभोरुद्वयान्वितम् चारुजानुयुगम् चारुजङ्घायुगलसंयुतम् तुङ्गगुल्फारुणनख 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 प्रातदीधितिभिर्वृतम् प्रातदीधिभिर्वृतम् प्रातदीधिभिर्वृतम् नवाङ्गुल्यङ्गुष्टदलैः तवाङ्गुल्यङ्गुष्ठदलैः विलसत्पादपङ्कजम् पादपङ्कजम् विलसत्पादपङ्कजम् तुङ्गगुल्फारुणनख प्रातदीधिभिर्वृतम् नवाङ्गुल्यङ्गुष्ठदलैः विलसत्पादपङ्कजम् सुमहार्हमणिव्रात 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 किरीटकटकाङ्गदैः किरीटकटकाङ्गदैः कटिसूत्रब्रह्मसूत्र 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 हारनूपुरकुण्डलैः हारनूपुरकुण्डलैः सुमहार्हमणिव्रात किरीटकटकाङ्गदैः कटिसूत्रब्रह्मसूत्र हारनूपुरकुण्डलैः राजमानं पद्मकरम् राजमानं पद्मकरम् राजमानं पद्मकरम् शङ्खचक्रगदाधरम् चक्रगदाधरम् शङ्खचक्रगदाधरम् श्रीवत्सवक्षसम्भ्राजत् श्रीवत्सवक्षसम्भ्राजत श्रीवत्सवक्षसम्भ्राजत कौस्तुभं वनमालिनम् कौस्तुभं वनमालिनम् कौस्तुभं वनमालिनम् राजमानं पद्मकरम् शङ्खचक्रगदाधरम् श्रीवत्सवक्षसम्भ्राजत कौस्तुभं वनमालिनम् सुनन्दनन्दः प्रमुखैः सुनन्दनन्दप्रमुखैः पार्षदै सनकादिभिः सुरेशै ब्रह्मरुद्राद्यैः
नवभिश्चद्विजोत्तमैः सुनन्दनन्दप्रमुखैः पार्षदैः सनकादिभिः सुरेशैः ब्रह्मरुद्राद्भिः नवभिश्चद्विजोत्तमैः प्रह्लादनारदवसु प्रमुखैः भागवतोत्तमैः स्तूयमानं पृथग्भावैः वचोभिरमलात्मभिः या पुष्ट्या गिरा कान्त्या कीर्त्या तुष्ट्येलयोर्जया विद्यया विद्यया शक्त्या मायया च निषेवितम् विलोक्य सुभृशं प्रीतो भक्त्या परमया युतः दृश्यत्तनूरुहो भाव परिक्लिन्नात्मलोचनः विरागद्गदया स्तौषीत् तत्त्वमालम्ब्य सात्वतः प्रणम्य मूर्ध्नावहितः कृताञ्जलिपुटः शनैः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूरप्रतियाने एकोनचत्वारिंशोऽध्यायः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे अक्रूरप्रतियाने एकोनचत्वारिंशोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।
जीवनस्मरणं गोविन्दा